श्रीमद्भगवद्गीता प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् तच्चैनं पाण्डुपुत्राणा आचार्य मम तीक्ष्णं व्यूढं परपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विवादस्य महारथः दुष्टकेतुसकीर्तनः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजस्य वीर्यवान् सौभद्रो द्रौपदेयश्च सर्वे महारथः अस्माकं तु विशिष्टाये तानि बोधाजिजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तां ब्रवीमि भवान् भीष्मस्य कन्यस्य उपस्य तमितिञ्जयः अश्वत्थामा विकन्यस्य सौमदत्ती सदैव च अन्ये च बहवः शूरा मदत्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं भवान् भीष्माभिरक्षितं पर्याप्तं तिजस्माकं बलं भीष्माभिरक्षितम्।